अग्निं प्रणीयोपसमाधाय अग्निं प्रणीयोपसमाधाय अग्निं प्रणीयोपसमाधाय अग्निं प्रणीयोपसमाधाय अग्निं प्रणीयोपसमाधाय तमभित एता अभीष्टका उपदधाति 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 अग्निहोत्रे दर्शपूर्णभासयोः अग्निहोत्रे दर्शपूर्णभासयोः अग्निहोत्रे दर्शपूर्णभासयोः अग्निहोत्रे दर्शपूर्णभासयोः अग्निहोत्रे दर्शपूर्णभासयोः पशुबन्धे चातुर्मास्येषु पशुबन्धे चातुर्मास्येषु पशुबन्धे चातुर्मास्येषु पशुबन्धे चातुर्मास्येषु पशुबन्धे चातुर्मास्येषु अतो आहुः अतो आहुः अतो आहुः अतो आहुः अतो आहुः सर्वेषु यज्ञप्रतिष्ठिति सर्वेषु यज्ञप्रतिष्ठिति सर्वेषु यज्ञप्रतिष्ठिति सर्वेषु यज्ञप्रतिष्ठिति सर्वेषु यज्ञप्रतिष्ठिति अतः स्नाहारुणस्वाजम्भुवः अतः स्नाहारुणस्वाजम्भुवः अतः स्नाहारुणस्वाजम्भुवः अतः स्नाहारुणस्वाजम्भुवः अतः स्नाहारुणस्वाजम्भुवः सावित्रस्तर्वोऽग्निरित्यनरुढङ्गं मन्यामहे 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 नानावा एतेषां वीर्याणि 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 कमग्निं चिनुते कमग्निं चिनुते कमग्निं चिनुते कमग्निं चिनुते कमग्निं चिनुते